विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये अमृतात्मादमेघाभम् अमृताहरणं विभुं पाञ्चरात्रागमाचार्यं वन्दे वैकुण्ठभूपतिं विश्वक्सेनं ददातार्क्षं भरद्वाजकपिञ्जलं वसिष्ठादिमुनीन् वन्दे अंचरात्रप्रवर्तकान् अस्मद्गुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः अस्मत्परसर्वैष्टिगुरुभ्यो नमः अस्मत्परमेष्टिगुरुभ्यो नमः। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रयेत्। गोविंद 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 अस्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराह क्षेत्रे सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुर्याग्रहारे अस्मिन् वर्तमाने व्यावहारिकचान्द्रमानेन प्रभवादिषष्टिस्त्री विजयाभ्युदय नाम संवत्सराणामध्ये मंगलकर शोभकृतनाम संवत्सरे उत्तरायणे वसंत ऋतु वैशाखमासे कृष्णपक्षे त्रयोदश्यां शुभऋतौ वासरः सौम्यवासरयुक्तायां शुभनक्षत्रां रेवती नक्षत्रयुक्तायां श्रीविष्णुयोगकरण शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभऋतौ श्री भगवदाज्ञया भगवत्प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थम् अस्य यजमानस्य गोत्रोद्भवस्य అందరూ మీ పేరు గోత్రం స్మరించుకోండి. మీ పేరు, మీ పిల్లల పేర్లు, భార్య పేరు, అందరి పేర్లు స్మరణ చేసుకోండి. எல்லாரும் உங்களோட பேரு गोत्रम स्मरण பண்ணிக்கோங்க. நட்சத்திரம் பேரு ராசி எல்லாம் स्मरण பண்ணிக்கோங்க. आपका गोत्र नाम स्मरण कीजिए. ममा बोलिए सब लोग. ममा जपंडी. ममा क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सकल कल्याण समृद्ध्यर्थं महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं विशेषतः మీరు ఏ సంకల్పం చేసుకొని అమ్మవారికి ఈ కళ్యాణోత్సవం నిర్వర్తిస్తున్నారు అంటే ఏదైనా కోరికతో కానీ లేదా మొక్కుబడిగా అమ్మవారికి ఈ యొక్క కళ్యాణోత్సవం చేయించి తెలుసుకుంటే అది ఒకసారి సంకల్పించుకోండి. எதனால இந்த கல்யாணோற்சவத்தை நீங்கள் சங்கல்பம் பண்ணீங்களோ பண்ணிட்டுருக்கீங்களோ அது ஒரு வாட்டி மனசில் प्रार्थना பண்ணிக்கோங்க. किस कामना के लिए आप ये उत्सव कर रहे हैं उस कामना का मन में प्रार्थना कर लो. ममा बोलिए. ममा मनो उभीष्ट फल सिद्ध्यर्थं महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं श्री अलर्मेल बंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम् आचार्य अनेन सहायेन कारयिष्ये. अलमेल मंग वरद गोविंदा गो.
संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु वेषजं सन्नोऽस्तद्विपदे संचतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। अभिरक्षादित्वनां प्रजापोषवृद्धारादे भवत्रं यादवेदं देवं वाङ्गजतमः विश्वाय सूर्यं येनापावगजपुरण्यं दञ्जनाौ अनो संवारणमस्यासे देव्याद्धर्यो आगदघरतेन सूर्यध्वजा यज्ञसमं जाते तं रत्नदायं वेणस्तोदयच्छिद्रं देवानाम् आनैलाभिर्विदधेडदत्तविद्वानारत्तविदा देवयेतो अपयदा युवानो मत्सादानो विश्वं जगादपित्रेमानीषा यदत्तगच्छाविद्वहन्नुदगाभिदोर्या सर्वं तदन्त्रदेवते विश्वदर्दोर्या विश्वमाभाजरोजनं तत्सौर्यदेवत्वं नन्नायत्वं मध्यागतोर्विदाभ्योदन्याभारा यदेदयक्तहरिदत्तहत्ताद्रात्रेवादत्तरदेवत्मे तन्मित्रत्यवरोणञ्चाभिचक्षसूर्योरभङ्गणसेद्यौरपत्ते अनन्तमन्यत्रधादत्यवादकृष्णमन्यद्धरतः सम्भारन्ते आदितोर्यबलादित्यमहा आदि मास्ते ततो माहिमापालन्तते ध्यादेव महा आदि वत्सोर्यश्ववादा महा आदि तत्रादेव महा आदि मन्नादेवानामधुर्यपुरोहितोपभज्योदरदाभ्यं श्रायन्तैवदोर्यं विश्वेदन्द्रस्य भक्षता ततो न जाते जनामानवोजसा प्रदेभागं न देदिमा अद्यादेवावुदिता सूर्यस्य नरग्राधपुरदानरावत्याद् तन्नो वरुणो मामहन्तामदेतिस्यन्धः पृथिवी उदद्यौः आकृष्णेन रजादवत्तामानो निवेदयन्नमृतं मर्त्यञ्च हिरण्ययेन सवितारथेना देवो जादिभुवानानि पश्यन् समास्त्वाग्नऋतवो वर्धयन्तु संवत्सरार्षायो जाने सत्या सन्दिव्येनादितिरोचरेण विद्वाभाहि प्रतिदस्ततस्तः
सञ्जयध्वाग्ने प्रजाबोधयैर्मुच्यमहते सौभागाय माचार्यदुपदत्तादेग्ने ब्रह्मानध्ये सदस्तन्तु मान्ये त्वामग्ने वृणदे ब्राह्मणाय अग्ने संवराणे भवानः सपत्नहानो अभिमाददित्यस्वेगजाहृग्यप्रायच्छन् यैवाग्नेऽधिधारयारयं मात्वानिक्रन्वोर्वजितोऽनिकारिणाः शक्रमग्ने दुयमामत्तुभ्यामुपसत्ता वर्धतान्ते अनर्थतः क्षत्रेणाग्ने त्वायुत्सङ्गरावत्वमित्रेणाग्ने मित्रदेयजतस्वा प्रजातानां मध्यमत्ताय धिराज्ञामग्ने विहव्यो देदिः अदनिहो अदित्रिधोच्यदित्यमध्यरादमग्ने वेत्वाग्ने दुरिदादहत्वाधत्मभ्यग्ने सकवेरग्रयन्दाः अनाभिर्ष्य जातवेदा अनेक्षुदा विरालग्ने क्षत्रवृद्धेदिः विश्वाधा प्रपञ्चन्मानोषेर्भयशिवाभिवद्यवरे पाहिनो हृदे जगत्पदयदवेदर्पोदयेनख्यसग्रहृदयेषाहि वर्धेनं महते सौभागाय विश्वाय नमो वदन्तु देवाः आमात्रा भूयाददयत्यमध्यप्रगत्पदे अभिदत्ते रमुञ्जः प्रत्योहतामस्मिनामत्युमस्मात् देवानामग्ने बृहदादेः उद्वयन्तमादस्वरित्वपश्यन्तौत्तारम् देवं देवत्रासूर्यमगन्मज्योतिरुत्तमम् समिद्धो अञ्जन्कृतारं मतेनाङ्कृतमग्ने मधो मत्पिन्वामानः वाजेवः राजनं यातवेदो देवानां वक्षप्रयमादस्तम् हृदयनाङ्गं तथा देवयानां प्रजानन् वाज्यप्रेतदेवान् अनस्वादत्ते प्रतिदस्तदं साग्यस्मस्मै यजमानाय देहि येभ्यस्यादिवन्दराजन्नादस्यादनान्यज्जदप्ते देवेर्वदोषाप्रीतं वह्न्यं वहत जातवेदाः तीर्णं वर्गस्तुष्टरे माजुषानोर्भदप्रथमानं पृथिव्यां देवेभ्ययुक्तमले दत्तजोषास्योणं ग्रह्णासो विदेदाधातो एतावो वत्सुभया वित्तरोपाविपक्षो विश्वयामाना उदातैः विश्वासदेवसंभावानाद्वारो देवे सुप्रायणा भावन्तो अन्तरामित्रावरो नाचरं देवं यज्ञानामभिधं विधाने हिरण्यदोदल्पेरतद्दयोनादयामि प्रथमावाक्यदर्दिनाः सुवर्णाः देवो पश्यन्तौ भुवानानविश्वा अभिप्रयं चोदनावामिमानाहोता राज्योतिप्रदिशदिशन्ता आदित्येर्णो पारादेवक्षयज्ञे सरस्वती जगरुद्रेर्नावेद विलोपहोतामसोभिस्तजोषाः यज्ञो देवेरमुदरदत्ता तोट्टा वीरं देवकामं जजानत्तोट्टुरभागायतः सरस्वाः तोट्टेदं विश्वं भवानं व्यानभः कर्तारामहयक्षोदः अश्वागतेनत्मन्यासमग्ध उपादेवान् रदधत्पादायेत वनस्पतिर्देवलोकं प्राजानन्नग्निना हव्यास्वादितानि वक्षते प्रजापतेस्तपादावावृधानस्तज्जातदृशयज्ञमग्ने स्वाहावृतेन अभिषाः पुरोगाजायिताद्य अभिरादन्तु देवाः केतं कृण्वन्ना केतवे वेदो मर्या अपेदे समषद्भिरजायथाः
जीमोदस्येव भवति प्रदेकं यद्धर्मे यादे समदामुपस्थे अनाविद्यया तन्वादयत्वज्ञादत्तावर्मानो महिमाभिवर्त्व धन्वानागा धन्वानाजन्याय मधन्वानादेव्राः समदाजयेम धनसद्रारपगामं कर्णात् धन्वाना सर्वा प्रतिधाजयेम देवादरन्ते समाने वयोषाम देवापुत्रं वेपदापस्ते अपशत्रान् विद्यदाग्रं विधाने आश्रयमे विस्फुरन्ते अमित्रान् रक्षन्ते वेदागाने गन्धकर्णं प्रयङ्गदखायं परिणत्वजहना योषेवदन्ते विददादं पुण्या यज्ञसमाने पारयन्ते अहेरिव भोगे प्रियेदिवाहं जाया एदिं पारिबाधामानः अस्मघ्नाविद्वान् विद्वान् पुमान् पुमाख्य संवरे पादविद्वदाः भक्वेनां पितावतरच्च पुत्रस्य त्यागनादि समानावगत्य सुपर्णं वच्च प्रकोच्चादन्तो गोभिस्तन्नद्धापदति प्रदोदः यत्राररत्नं च विचत्रादत्रात्मं भविनावत्सर्वायज्ञदन् वनस्पतभीष्वं भूयात्मसागा प्रतरानस्य वीराः गोभिः सन्नद्धोदवेलयत्वास्तादेदेदजत्वानि तदेदत्तन्नयति भाजनः पुरो यत्रा यत्र कामयादेन्द्रारतिः अभेदो नाम महिमानं गणाय दमनः पश्चादनो यच्चन्द्ररत्मजाः आजं गन्धसान्वेषां जघना उपाजघ्नते अस्वाजनपदेदसास्वादमञ्चोदय उपस्थादय पृथिवीमुदज्जां भूरुत्थादे मनोधां विष्ठेतं जगादे सदान्तवेदजोरिन्द्रेण देवयन्तुरान्तवीजो अपाधेदशत्रून् यदाक्रान्तप्रथमं जायामानवज्जां समुद्रातवापुरेशात् हेरस्यापक्षाहारिणस्य बाहो बद्धस्य महेशासन्ते अर्वन् यमेन दत्तं धृतयेन मायनगिन्द्रायनं प्रथमो अध्यादिष्टते नन्दर्वास्करधनामागुप्नाश्चोरादत्तं वदभो निरादट्ट अजेजमात्यादित्यार्वन्नजत्रदाह्येन व्रतेन अधिसोमेन धमजाविवृत्ताहस्तेत्रीणि दिविबन्धनानि त्रीणिदाहुर्दिविबन्धनानि त्रीण्यप्सुत्रीण्यन्तमुद्र उदेवामेव रोनक्षान्यत्रादाहुपारं जनित्रम् इमा देवाजन्नभमाद्यानानि मादपानाङ्गजनतर्निधाना अत्रादेवत्राराधनामत्यमृत्ययाभिरक्षन्ति गोपाः आत्मानं देवनागराजानामुपोधिपापतयन्तं पतङ्गम् शिरोपद्यं पदवज्जगाभिररेण विर्जगामानं पदत्रे अज्ञादेरूपमुत्तममापद्यं जगेशमानमिषापदयोः यदा देवत्तो न भोगमानलादित्यजिष्टमोषाधिरजेगः अनद्वारथो अनुमर्योर्वन्नदावो न भगक्कनेः अनुव्रातादज्जमादक्षमे जरणो देवामानिरे वीर्यन्ते हिरण्यशृङ्गायाज्जपाधमनोजभावरयन्द्रासीत् देवायुधस्याभिरद्यमाजन्योर्वन्दं प्रथमो अध्यदष्टते ेर्मान्दादच्चलेकमध्यमादः सग्गादोराणादो दिव्यादो अध्याः अग्रदाये वज्रेणदो यादन्ते यदाक्षरद्दिव्यमन्त्रमस्ताः तवतरेरम्बदयट्वरवन्तवाजित्तं वादाय भद्रदेवान् तव शृङ्गा
यद्धोराणाचरन्ते उपप्रागाद्यशानं वाञ्चर्वा देवत्रे च मनसादिध्यानः अजपुराणीयते रामे रच्यानो पश्चात् कवयो यन्तिरेभाः उपप्रागात् परमं यत्तदत्तमर्वाौ अच्छापितरं मातरं च अद्या देवाञ्जुष्टातमो गम्या अथाशेवार्याणि समिद्धो अद्य मनोषोदरो न देवो देवान्याधिजातवेदः आगवः शिखित्वान्तं दोदः कविराजप्रदेताः तनो नपात्पदरदज्जयानान्मुद्धासमञ्जान् स्वादयाजजिह्वा मन्मानि देवरथयज्ञवृन्दं देवत्रेयागुणज्ञध्वरन्नाः नरादज्ञदज्ज महिमारामेषामुपस्तोषामय जदस्या यज्ञैः येदुक्तदा वस्तुजायोदयन्तातुदन्तु देवाभयानि हव्या आजिह्वान एन्द्यो वन्दज्जायाज्ञे वचोभिस्तजोषाः त्वं देवानामदयक्वहोदायेनान्यक्षितो यजेयान् राजेरं परगे प्रतिधा पृथिव्यावस्तारत्यावृज्यते अग्रे अन्माप्रहदेविधरं मरीयो देवेभ्यो अदेदयेश्वानम् यजस्वदेरुर्भयाविद्रायन्तां पदेभ्यो न जनाय शुम्भामानाः देवी यद्वारोगतेरविद्यमिन्वा देवेभ्यो भवदतु प्राजनाः आयुष्मयन्ते जदेवुपागे उषासानत्तादत्तान्योनौ दिव्ययोजाने बृहदेतो रुक्मेऽधिश्रियज्ञादुक्रभिषं ददाने देव्याहोदारा प्रथमाधुवाचामिमानायज्ञं मनोषो यजध्यै प्रचोदयन्तामितधेषकारो प्राचीनं ज्योतिप्रतिधादिशन्ताम् आनो यज्ञं वारादेतो यामेत्विलामनुष्वति अचेतयन्ति विश्वो देवेर्बर्हिरेदग्गस्यो नग्गादरस्वते त्वपादस्तुदन्तो येमेऽद्या वा पृथिवी जनित्रे रूपैरभिघ्नसद्भुवानानि विश्वाः तमज्जोतिर्षितो जजेय
प्राचीनं वर्गे प्रतिधाः पृथिव्यावृत्यते अग्रे अह्नाः व्यप्रदते पितरं वरेयो देवेभ्यो अदिदयास्योनं यजस्वतेर्वया विश्रायन्तां पदेभ्यो नजराय शुम्भामाणाः देवी यद्वारो प्रगतेर्विश्वमिन्वा देवेभ्यो भवतु सुप्राजनाः आयुष्वयन्ते गजते उपाहाके उषाधानत्ता सततान्योनौ दिव्यजोषाने प्रगतेशो रुक्मे अधिश्रियज्ञशुक्रभिषं दधाने देव्याहोदारा प्रथमादुवाचमिमाना यज्ञं मनोषो यजध्ये प्रचोदयन्ता विदधे षकारो प्राचीनं ज्योतिप्रतिधादिसन्ता आनो यज्ञं पारादेतो यामेऽत्विलामनुष्वति अचेतयन्ति तिस्रो देवीर्बर्हिरेदग्रस्यो नग्गधरस्वते स्वपादस्सदन्तो यजिमेऽद्या वा पृथिवी जनित्वे रूपैरभिग्गसद्भुवानानि विश्वाः तमज्जोदर्शितो जजेयान् देवं दट्टारमः यक्षि विद्वान् उपावासृजत्मन्याः समञ्जन् देवानां पाथा ऋतुथा अवेग्गषे वनस्पतिः समिता देवो अग्निः स्वदन्त हव्यं मदो नागतेन सद्यो जातो व्यामिमेदयज्ञमग्निर्देवानामभवत्पुरोगाः अस्य होतप्रतिश्रुतस्य वाचि स्वाहा गतज्ञ अविरदन्तु देवाः अग्नये गायत्रा यत्र वृतेराधं धराजाट्ठागापारयन्द्रायत्रेष्टो भाजपञ्चदशाय वाराये गाददकपालो विश्वेभ्यो देवेभ्यो जगते सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुभाभ्यामेकविघ्नसाभ्यां वैराजाभ्याम् अयत्या बृहस्पदाये पान्तायत्र नवायादक्पराजरुद्र मित्र ओष्णेहायत्र यत्र गदाय रैवताय द्वादशकपालप्राजापत्यच्चरुरदित्यै चरुरग्नये वैश्वानराजद्वादशकपालो नो मत्या अष्टाकपालः आग्नेयकृष्णङ्ग्रे वत्तारत्वते मेषे बभ्रसौम्यभोष्णस्यामश्चेदविष्टो भारगत्पद्यशिल्पो वै त्वदेवः ऐन्द्रोर्णो मारुतकल्माषा ऐन्द्राग्नः सग्गहितो दौरामत्सामित्रो वारुणकृष्णयेकादिपात्पेत्वाः अग्नजनेकवदे रोहिताञ्जरणड्वाणदोरामोदामित्रो सौराजतनापि वै त्वदेवोऽभिसङ्गोदो भरौ मारुतकल्माषाग्नेयकृष्णोजस्सारस्वते मेषेवारुणपेत्वाः अस्याजराजोधमामरित्राच्छद्दो माधो अग्नजपावकाः ऋषेतयस्त्रादो भरण्यवो वनर्षदो वाजवो न सोमाः अराजो धूमकेतवो वाताजोत उपद्यवे यथान्तपदाग्नयाः यजानो मित्रावरोणायजा देवामृतं बृहद आग्नेयक्षिष्वन्तमं इक्ष्वाहि देवहोदामावस्वामग्निरतिरेव योदा पूर्वस्यादः द्वे विरोपेदरतस्वध्ये अन्यान्या वत्समुपाधावयेते अरेरन्यस्यां भवादिस्वधावान् शुक्रो अन्यस्यां ददृशे सुवच्चाः अयमेऽप्राथमोधाय धातृबृहदायजट्टोऽध्वरे स्वीड्याः यमप्रावाणो मृगावो विरुचर्वणेन चित्रं विभ्रं विदेवीजे ीणे ददात्रे सहस्राण्यग्निं द्रग्गादज्जा देवानवाजाधपर्यन्न औक्षरन् कृतेरस्त्रोणन् बर्हिरस्मादित्वदारण्यासादयन्ताम् मूर्धां दिवो भारतं रोधिव्या वैश्वानरमृता जातमग्निं कविज्ञं सम्राजमतिथिं जाना पुन्नापात्रं जयन्त देवाः अग्निवत्राणे जङ्घलद्रविडस्वमे पुण्या समद्धः शुक्राहुदः विश्वेभिस्वाम्यं मद्भग्नचन्द्रेण वायुना विभामिन्द्रदामाभिः आयुधेर्वपदन्ते धानट्सुरे दोनिषक्तं जौरभिगे
अग्निश्रद्धामनभज्यं विवानज्ञस्वाज्यम् रजसूदयच्छ अग्ने श्रद्धामहते सौभागाय तवज्जुम्ना तमानि सन्तो सूर्यात्पत्यग्रममाक्रो नश्वशत्रो यथा महाग्रमसे त्वाग्हि मन्त्रदामर्कदोकैर्वा ब्रह्महे महेन स्वाश्यग्ने इन्द्रन्नत्वा सवासा देवता वायुं प्रणन्ति राधा शारदामाः त्वे अग्ने प्रियासस्तन्तु सूर्याः यन्तारो ये मघवानो जनानावान्तयन्तगोनाः श्रुतिश्रुत्कर्मवह्ने देवैरग्ने तयावाभिः आसेदन्तपरगषे मित्रार्यमा प्रातर्यावानो अध्वरम् विश्वेषामतेतरयज्ञयानां विश्वेषामते धर्मानुषाणाम् अग्निर्देवानामवावृणानस्तो नृलेको भावत जातवेदाः महो अग्नेः सामिधानस्य सर्वण्यनागामित्रे वरुणे स्वस्ते श्रेष्ठे श्यामलभिदस्वमे मनदत्तेवानामोऽद्यावृणीमहे आपश्चित्तर्यो न गावो नक्षं पतञ्जारितारस्त इन्द्र याहि वायुन्नहितोच्छात्वग्रहिते वर्धयासे विभाजान् गावोपावतावतं महे यज्ञस्यारप्सुधा उपाकर्णाहिरण्या यदज्जसो नमुदितेनागामित्रोर्यमा सुवादे सभिता भगाः आसुदेशं यदश्रियज्ञोरोदश्चोरभिश्रियं रसादाधेयवृषभं तं रत्नधायं वेणश्चोदयत् आदिष्टन्तं परविश्वे अभूषं श्रियोपधानश्चरधिश्वरोदिः महत्तद्दृष्टोऽसुरत्यनामा विश्वरूप अमृतानि दस्तौ प्रवो महे महिन्द्रामानाजान्दसोच्चा विश्वानाराय विश्वाभुवे इन्द्रस्य यस्य सुमागच्छोदहोमजस्ववारुण्णञ्जरोदादेशपर्यताः बृहन्नतिस्मये शाम्भूरे सप्तं प्रधस्वरोः येषामिन्द्रो जुभासखा इन्द्रायमच्छन्दसो विश्वपर्वाभिः महाविरोजाता इन्द्रावृत्रमारुणोच्छब्दाने प्रमाजनाममिनाद्वत्पानिधिः अहं व्यग्रसमुदक्वनश्वाविध्येनाग्रणोद्धाम्याः कुतस्त्वमिन्द्रमाहेनस्तन्नेको जातर्पथे किन्दायित्था सम्रज्यते समराणस्य भारैर्भोजेस्तन्नारिभोजत्ते अस्मै महा इन्द्रो जवोजात कदा जनस्तरेराज कदा जनप्रयुज्यते आदत्ता इन्द्राय वप्पन्तापय पूर्वं गोमन्तं ददृक्षान् सकस्संये पूर्वपुत्रां महेन्द्रसकस्राधारां बृहदें ददक्षन् इमां हेदयं प्रवारे महे मध्यस्तोत्रे धरायुक्तानजे तमुत्सवेन प्रथमेनादाधेमिन्द्रं देवादस्सवासामधन्वन विद्वान् प्रगद्देवदधाम्यं मध्वायन्तदज्ञवासा अविकृतम् वादाजोतो यो अभिरक्षादित्मनः प्रजापूर्वपुरुधा विराजते उदुत्यं जातवेदसं देवं वाहन्ति केतवाः दृशेश्वाय सूर्यं येन पापगजक्षाधा पुरण्यं दञ्जनाौ अन संवारणपत्यादे देव्याध्वर्यो आगादग्ररथेन सूर्यत्वजा मध्वा यज्ञसमञ्जाते तं रत्नधायं भेणश्चोदयच्छित्रं देवानाम् आनहिलावरविदधेणुदत्तविद्वानारच्चभिता देवजेतो अपि यथा युवानो मत्सादानो विश्वं जगादपि पित्वे मानीषा यदत्यगच्छावित्रहन्मुदगाभिधूर्या सर्वं तदेन्द्रदेवसे तरणर्विश्वदर्दतो ज्योतिष्कृतादिसूर्या समाभातिरोचनं तत्सूर्यच्च देवत्वं नन्माहित्वं मध्यागतोर्विदा दग्धसञ्जाभार यदेतयुक्तहरिदत्तदत्तादाद्रात्रिवादस्तरुदेशमस्मै तन्मित्रजवरोणस्याभिदक्षे सूर्यो रूपं गृह्णतेज्यवृपस्ते अनन्तमन्यदृशादच्च पादकृष्णमन्यद्धरितः सम्भारन्ते वन्महान् आदिसूर्यबलादित्यमहान् आसि
महस्ते सतो महिमा भारत्सते जादेव महादे भट्टोर्यस्ववाद महादत्रादेव महादे मन्नादेवानामधुर्यप्रोहितो विभज्यो धरदाभ्यं सायन्देवधूर्यं विश्वेन्द्रस्य भक्षता वसो न जाते जनामानभोजासा प्रते भागं नदेदिम अद्यादेवादेधासूर्यस्य नरग्गादप्रभृतानिरापद्यात् तन्नो मित्रो वरो नो मामहन्धामदे दस्यन्धो पृथिवी उदद्योः आकृष्टे मदजाधावत्तमानो निभेदयन् ममतं मर्त्यञ्च हिरण्येन सभितारथेन देवो यादिभुवानानि पश्यन् प्रवावृजेषु प्रजा बर्हिरे रामा विश्वदेवभीरेदयाने विशान्तोर्वजपूर्वोदं वायुपूषा स्वस्तयेन हित्वान् इन्द्रवायो बृहस्पतिं मित्राग्निं भूषणं भयम् आदित्यान् मारुतं घनम् वरुणप्राविदा भुवन् मित्रो विश्वाभिरोतिभिः करादान्नस्वराधातः अधेन इन्द्रैषां विष्णो सजात्याम् इदामरुतो अश्वेन तं रत्नदाजं वेणोच्चोदयद्येदेवाधानहिलाभिर्विश्वेभिश्वं मध्वमादश्चर्षणे दतः आग्नयन्द्रवरोरमित्रदेवाः सर्धप्रयन्तमारुतो दविष्णो रुद्रोदग्ना पूषा भगः सरस्वती दुषन्ताम् इन्द्राग्ने मित्रावरुणादे दिग्गस्व पृथिवी अन्यां मरुतः पर्वतान् अपः वे विष्णुं पूषणं ब्रह्माणस्पतिर्मन्त्रं वदन्त्यं वे विष्णुं पूषणं ब्रह्माणस्पतिर्वगन्नसग्गसग्गसभितारमोदये अस्मै रुद्रामेकणापर्वादादो रुद्रहस्तेवराहुतो सजोषाः यस्सग्गजातयस्तु पदेदाये भद्रयन्द्रज्येष्ठास्मान् आवन्तु देवाः अर्वाञ्चो अद्याभवताय जत्रावो आधिपयामानो व्ययेयम् त्राध्वन्नो देवानुजरो विगस्यत्राध्वं कर्तादामुपदो यत्राः विश्वे अद्य मरुतो विश्वावो ते विश्वे भवन्तोऽग्रजत्वमिद्दाः विश्वेनो देवावदामन्तु विद्वामस्तु द्रवीणं वाजो अस्मै विश्वे देवा शृणुते मग्गहवं मे ये अन्तरिक्षे जपपद्यभिष्ठा ये अग्निजग्वादभायत्रादस्यात्मन् बर्हिरे मादयध्वम् देवेभ्यो हि प्राथमं यज्ञयेभ्यो मृतत्वग्गे सुपसे भागमुत्तमम् आदिद्धामानग्गदवितर्यो नरेण जेनादेविदामानोषेभ्यः प्रवायो मच्छा बृहते मानेषा बृहद्रायं विश्ववारग्गरथप्रां दुदद्यामानजितपत्यामान कविः कविमे यक्षसि प्रयज्य इन्द्रावायो यमे युता उपप्रजाभिरागतम् इन्द्रावो वामदन्ते मित्रग्गाहो वे बोधदक्षं वरोणं च रजाधारम् धियं गदाधेयज्ञसाधन्त दस्राजुवागावस्तुतानाहत्या वृत्तपरेहिणः आयादग्गरुद्रवर्तने तं रत्नदायं वेणुश्चोदयते विदद्धते सरमारुग्गमग्नैर्महिबाधः पूर्व्यग्गसत्यग्रहः अग्रन्वे सुदत्यक्षारानामच्चारवं प्रथमाजानदीकान् नायस्वधमवेदन्नन्यमस्माद्वेयस्वानरात्पूरहेतारामग्नेः ये मे नमवृदन्नमृता अमर्त्यं वयस्वानरं क्षयित्रादित्याय देवाः उग्रावे घनिना मृधा युद्धाग्ने आवामहे तानो मृडादये दृधे उपास्मै गायधानरप्पलानायेन्दावे अभिधेवान् यक्षते ये त्वा इहत्ते मगवन्नवर्धन्येषां हरे आरिभोजे गैष्टौ ये त्वा नूनमानमदन्त विप्राकृपेन्द्रसोमग्गसगानो मरुद्भिः जनिष्ठा उग्रस्सहादे धुरायामन्द्रवो इष्टो गुलाभिमानः अवर्धन्निन्द्रं भरतश्चिरत्रामादायद्देवं तदनन्दनिष्ठा आधूना इन्द्रवृत्तान्नस्मागामर्थमागाहि
महामहेभिरोदभिः तमेन्द्रप्रदोद्दशभिविश्वाजस्पृधाः अधस्तिहाजानिता विद्यतो राजत्वं तोर्यरसुचतुरः अनुदेयजट्वन्दरयन्दमेयदच्छोरेजन्नमातरा विश्वास्ते स्पृतस्तदयन्दमन्यवे वृत्रं यदेन्द्रदूर्वासे आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान ज्योतिष्माकस्तेरस्वानादभक्यस्तवन्न विदवन्न रोचनो रोचमानशोभनशोभमान कल्याणः
भद्रायं विश्ववारकं उदद्यामानयुतपत्यामानः कविः कविमे यक्षसि प्रयुज्यो इन्द्रावायो जमे ददा उपप्रयोभिरागतम् इन्द्रावो वामुसन्तिः मित्रगहो वे पूतदक्षं वरोणं च रसादाथं धियं गतासेऽग्रसादन्ता तस्रायुवाकावस्वतारा सत्यावृत्तवर्षः आजादग्ररुद्रवर्तने तं प्रत्नतायं वेणश्चोदयते विदद्यते शरमारुग्रमग्निर्महिपाधपूर्व्यग्रसज्जक्रः अक्रन्नयसुदध्यक्षारानामच्चारवं प्रथमाजानदीगादे अहिस्पथमवेदन्नन्यमस्माद्वैश्वानर पूरयेतारामग्नेः येमेनमृदन्नमृता अमत्यं वैश्वानरं क्षयत्रादित्याय देवाः उग्रावे गणनामदायन्द्राग्ने आवामहे तानो मृळादयेदृशे उपास्मै गायत नरः पवामानायेन्दावे यक्षते ये त्वा इहत्ते भगवन्नवर्धन्ये साम्बरे आदिवो ये गयष्टौ ये त्वा नूनमानुमदन्ते विप्राट्पिपेन्द्रथोमग्रसगानो मरुत्वेः जनेष्टा उग्रस्सखासे तुराजा मन्त्रवो जष्टो बगुलाभिमानः अवर्धन्निन्द्रं मरुदस्य तत्कामाता यद्वीरं ददनद्दनिष्ठा आतो नायन्द्रवर्त्रहन्नस्माकामर्दमागाहि महान्महेभिरोतिभिः त्वमिन्द्रप्रतोत्तश्रभिविश्वासस्पृधाः अधस्तिहाजानिदा विश्वतो रासित्तं तोर्यतर्षतः अनोते तुष्पन्तुरयन्तमेयदक्षो नेजसन्नमातरा विश्वास्ते स्फुतस्ततयन्तमन्यवे वृत्रं यदेन्द्रतोर्वासि यज्ञो देवानां प्रत्येति सुम्नमादित्यासो भवाता मृळयन्ताः आवोर्वासे सुमदर्वा विद्यातग्रहोच्छिद्या वारिवो वित्तरासात् अदब्धे विस्सवितः वाजभिष्वग्रशिवेभिरद्यपरे पाहिनो गयम् हिरण्यजग्पस्य पितायनं व्यासे रक्षामाकर्णो अगसग्गतये सता पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुभद्राय च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा